अस्पतिभ्यो दिसंवृतान्तान्न इषमोर्जन्धत्तमरुतः सगुम्रराणाः अस्मग्गस्तेक्षितमन्तेश गच्छति यन्धिष्मः भद्रस्य त्वावाकयाग्ने परिव्ययामसे पावका अस्मभ्यगुं शिवो भव हिमस्य त्वा जरायुनाग्ने परिव्ययामसे पावका अस्मभ्यगुं शिवो भव उपा आशुशिशानावृषभो न युग्मो घनाघनः क्षोभनश्च विषमीनाम् सङ्क्रन्दनो निविश एकवीरः शतगुंसेन अजयत्स्वाकमिन्द्रः सङ्क्रन्दनेनानिविशेन जिष्णुना युत्कारेण दुष्ट्यबलेन धृष्णुना तदिन्द्रेण जयत तत्सहद्भयुधो नर इषुहस्तेन वृष्णा स इषुहस्तैः सनिषङ्गिभिर्वशेषगुस्रष्टा स युध इन्द्रो गणेन संसृष्टजित्सोमपाबाहुषभ्योद्बधन् वा प्रतिहिताभिरस्ता बृहस्पते परिदीयारथेन रक्षोहामित्रागुम् अपबाधमानः प्रभञ्जन् सेनाः प्रवर्णोऽजुभाजयन्नस्माकमेध्यपिता रथानाम् गोत्रभिदम् गोविदम् वज्रबाहुं जयन्तमज्मप्रवृणन्तमोजसा इमगुं सजाता अनुवीरयध्वमिन्द्रगुं सखायोऽनुसगुं रभध्वम् बलविज्ञायस्थविरः प्रवीरः सहस्वानुवाजी सहमानउग्रः अभिवीरो अभिसत्त्वा सहोजाजेत्रमिन्द्ररथमातिष्ठ गोविद अभिगोत्राणि सहसा गाहमानो दायो वीरः शतमन्युविन्द्रः दुश्यवनः पृतनाषाढयुभ्योऽस्माकपुंसेना अवतु प्रयुत्सु इन्द्र आसान् वेता बृहस्पतिर्दक्षिणा यज्ञः पुर एतु सोमः।